நம்ம சேனலை சப்ஸ்கிரைப் பண்ணி பெல் ஐகானை கிளிக் பண்ணுங்க. ஆல்ன்ற ஆப்ஷனை செட் பண்ணிக்கோங்க. அப்பதான் நாங்க போடுற வீடியோஸ் நோட்டிஃபிகேஷன்ல வரும். ஐகலி கல்மசநாசினி காமினி வைத்திக ரூபிணி வேதமயே ஷீரஷமுத்பவ மங்கள ரூபிணி மந்திர நிவாசினி மந்திரனுதே మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం. ఐకలి కల్మసనాశిని కామిని వైతిగ రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుచవాసిని దేవగణాస్తిరి పాదియుదే జయ జయ హే మదిశూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం.
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलि कल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम् ऐकलिकल्मषनाशिनि कामिनि वैतिगरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणास्तिरिपादियुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि परिपालय माम्
ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం
ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం ఐకలి కల్మసనాశిని కామిని వైతిగరూపిణి వేదమయే క్షీరసముద్భవ మంగళరూపిణి మంత్రనివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాస్తిరిపాదియుదే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి పరిపాలయ మాం